इयम् आकाशवाणी संस्कृतसौरभम् इति कार्यक्रमे भवतां समेषां स्वागतम्। अहमस्मि आभाजा। मया सह वर्तन्ते संस्कृतभाषासाहित्यमर्मज्ञाः विविधशास्त्रपारङ्गताः विशिष्टाः कवयः श्रीमन्तः भागीरथीनन्दमहोदयाः। भवतां हार्दं स्वागतम् अभिनन्दनं च महोदय। धन्योऽस्मि। श्रोतारः, भवन्तः जानन्त्येव यत् श्रावणमासस्य पूर्णिमायां तिथौ संस्कृतदिवसः भवति। सर्वप्रथमम् आवयोः पक्षतः संस्कृतदिवसस्य रक्षाबन्धनपर्वणः च भूयांसि वर्धापनानि नैकाश्च शुभकामनाः। भवतां कृतेऽपि भूयांसि अभिनन्दनानि अनेकाः शुभकामनाश्च। धन्यास्मि। अतः परम् आगच्छामः अद्यतनीयस्य विषयस्य उपरि। अद्य चर्चायाः विषयः अस्ति भारतीय संस्कृतेः मूलाधारः संस्कृतम्। सर्वप्रथमम् अस्माभिः संस्कृतिः किम् अस्ति इति विचारणीयम्। संस्कृतिः नाम किम्? मानव जीवनस्य आचार विचारः, जीवनशैली, कार्यव्यवहारश्च स्थूलरूपेण संस्कृतिपदस्य निहितार्थः। संस्कृति इति पदे समाजस्य धार्मिक, दार्शनिक, कलात्मक, नीतिगत क्रियाकलापाः, परम्परागत प्रथाः, भोजनं, संस्कारादीनां समन्वयः सन्निहितः अस्ति। ईदृश्याः संस्कृतेः आधारः अस्माकं प्राचीनतमा भाषा संस्कृतम् अस्ति इति उदाहरणमाध्यमेन स्पष्टं करिष्यामः। महोदय, किं सत्यम् एव संस्कृतं न केवलम् एका समृद्धा भाषा अपि तु संस्कारः अस्ति, व्यवहार ज्ञान शिक्षयित्री अस्ति। भवान् किं चिन्तयति इति वयं ज्ञातुम् इच्छामः। साधु पृष्टं भवत्या। वस्तुतः यस्याः संस्कृतेः विषये वयम् अद्य चर्चां कुर्मः, अपि च अयं च विषयः संस्कृतेः मूलाधारः संस्कृतमिति। वस्तुतः संस्कृतेः मूलाधारः संस्कृतमेवास्ति। संस्कृतं नैव केवलम् एका भाषा अस्ति एव, नास्ति संशयः, परन्तु तया भाषया अस्माकं भारतवर्षस्य आवेदात् आरभ्य इदानीं यावत् सर्वाण्येव कर्माणि, सर्वाः एव नीतयः, सर्वाणि च कार्याणि संस्कृतभाषया उल्लिखितानि सन्ति। किञ्च अस्माकं यानि नीतिशास्त्राणि वर्तन्ते, यानि दर्शनानि वर्तन्ते, तानि सर्वाणि एव संस्कृतभाषया लिखितानि वर्तन्ते। अतः कालक्रमेण इदानीं वयं स्पष्टं वक्तुं शक्नुमः यत् संस्कृतं न केवलम् एका भाषा, प्रत्युत इयं भाषा अस्माकं संस्कृतेः आधारः, पर्यायभूता च भाषा वर्तते इति वक्तुं शक्नुमः। किमर्थम् इत्युक्ते, यदि कमपि बिन्दुं वयम् उत्थापयामः तर्हि तस्यामेव बिन्दौ उपस्थितं यत् शास्त्रं, तत् शास्त्रं संस्कृतेनैव निहितमस्ति। भवती वेदान् पश्यतु, वेदे किमस्ति, यद्यदस्ति तत्तत् सर्वं संस्कृतभाषया एव अस्ति। अद्य न केवलम् अद्य, प्रत्युत आवेदादारभ्य इदानीं यावत् संस्कृतं न केवलं भाषा अपि तु अस्माकं समग्रा संस्कृतिः एव अस्मिन्नेव संस्कृते निहिता अस्ति इति संस्कृतभाषा अस्माकं संस्कृतेः मूलाधारः वर्तते। अपरं च भवती चिन्तयतु, का नाम संस्कृतिः? संस्कृतिः इति पदे कयोः पदयोः योगः वर्तते। संकृतिः, सं नाम सम्यक्, कृतिः नाम कार्यम्। तस्य पर्यायत्वेन वयं संस्कार इति पदं व्यवहरामः। अर्थात् यः संस्कारः सा संस्कृतिः। परन्तु संस्कारपदस्य कथनेन एवं भवति यत् केचन जनाः 16 संस्कारेष्वेव अस्मान् सीमितान् कुर्वन्ति, परन्तु संस्कृति इति कथनेन आङ्ग्लभाषया यत् कल्चर् इति उच्यते, सा समग्रा एव संस्कृतिः। अस्माकं बाल्यकालात्, शैशवात् आरभ्य मृत्युं यावत्, किञ्च अस्माकं समग्रां जीवनशैलीम् आधारीकृत्य या वर्तते सा एव संस्कृतिः। अतः भारतीय जीवनम् अस्माकं संस्कृतिं विना, अस्माकं अनुशासनं विना नैव अग्रेसर्तुं समर्थम्। इत्युक्ते इयं समग्रा जीवनसरणिः एव भारतीयानाम् एव संस्कृतिः। किञ्च तत्र वयं खेलान् नाम क्रीडाः अपि योजयामः, अस्माकं मनोविनोदः, अस्माकं चित्तरञ्जनम् इत्यादि सर्वमपि
वयं संस्कृतौ गृह्णामः। अतः संस्कृतिः अत्यन्तं व्यापकस्वरूपा वर्तते। तां च संस्कृतिं प्रबोधयति, तां च संस्कृतिम् उपस्थापयति अस्माकं संस्कृतं नाम संस्कृतभाषा। अतः संस्कृतभाषा एव संस्कृतेः पर्यायः, मूलाधारः इति कथनेन न किमपि अनौचित्यम्। अतः यथा भवत्या उक्तं यत् संस्कृतिः इति पदस्य, संस्कृतिः इति व्यवहारस्य यः मूलाधारः तदेव संस्कृतमिति तद् अत्यन्तं युक्तम्। धन्यवादः महोदय। यथा भवद्भिः उक्तं यत् संस्कृतं भाषया समम् उत्कृष्टजीवनादर्शस्य वाहकम् अस्ति। अतः अत्र समानतायाः उद्घोषं कुर्वन्तः ऋषयः उक्तवन्तः विद्या विनय सम्पन्ने ब्राह्मणे गविहस्तिनि शुनि चैव स्वपाके च पंडिताः समदर्शिनः। वसुधैव कुटुम्बकम् इति वाक्यांशः तथ्यमिदं प्रमाणयितुम् अलमस्ति यत् भारतीयायां संस्कृतौ प्रेम्णः, सौहार्दस्य, विश्वबन्धुत्वस्य च भावना तस्मिन् काले उत्कर्षम् आप्नोति स्म, यदा संसारस्य अन्येषु भागेषु मानवाकृतयः पशवः एव वसन्ति स्म। परं महाशय, यत्किं विश्वस्य आदिग्रन्थेषु वेदेष्वपि एतादृशं जीवनमूल्यं स्थानं भजते स्म। अत्यन्तं सुरुचिरः प्रश्नः। अत्र विचारयामः, वेदेषु किं किं नास्ति? यद् इदानीम् अस्ति तद् वेदेषु नास्ति इति किं प्रमाणम्? इदानीं यद्यद् अस्ति तत् सर्वं वेदेषु आसीत्, तस्य अनुस्यूतरूपम् इदानीमेव वयम् आचरामः। अतः वेदेषु समग्रं जीवनमूल्यं, समग्रः जीवनादर्शः तत्र परिवर्तते इत्यत्र नास्ति संशयः। तत्र कं बिन्दुम् आदाय अहं ब्रवीमि। पर्यावरणं भवतु, प्रकृतिः भवतु, जीवनं भवतु, जीवने उपस्थिताः जायमानाः पीडाः भवन्तु, पीडानां निराकरणम् अपि भवतु, किं किं नास्ति सर्वमेव अस्माकं वेदेषु निहितमस्ति। पर्यावरणविषये चिन्तयामः। इदानीं पर्यावरणम् आधारीकृत्य अयं तावत् कश्चन बलवान् प्रश्नः। पर्यावरणस्य सुरक्षा नाम किं नाम पर्यावरणम्? परितः आवृणोति इति पर्यावरणम्। अर्थात् अस्मान् किं परितः आवृणोति नाम अस्माकं प्रकृतिः। प्रकृतिः नाम का नाम प्रकृतिः? यस्यां प्रकृतौ सूर्यः अस्ति, चन्द्रः अस्ति, पृथिवी अस्ति, वृक्षाः सन्ति, लताः सन्ति, नद्यः सन्ति, पर्वताः सन्ति, समीरणः वर्तते, स्वच्छः समीरणः वर्तते। एतादृशान् सर्वानेव पदार्थान् आदाय मनुष्यः प्रकृतिः इति पदं व्यवहरति। अतः सा एव समग्रा प्रकृतिः वेदेष्वेव निहिता वर्तते। किमर्थम् इत्युक्ते तत्र किं प्रमाणं न, तत्र वेदेषु वयं पश्यामः, ऋग्वेदे इन्द्रसूक्तम् अस्ति। इन्द्रसूक्ते एवम् अभिहितमस्ति, हे इन्द्र, एतादृशान् पर्वतभूतान् मेघान् भवान् स्ववज्रेण प्रहरतु, ततः जलं निश्सरिष्यति, तस्मात् जलात् समग्रा प्रकृतिः सस्यश्यामला भविष्यति। एतत् किम् अस्ति? चन्द्रः। चन्द्रः नाम शीतलताप्रदायकः पदार्थविशेषः। एकः सूर्यः उष्णतां ददाति, सूर्यः सकलशक्तीनाम् आधारः, चन्द्रः समग्रशीतलतायाः आधारः। तर्हि अस्माकं जीवनस्य रक्षणस्य कृते सूर्यस्य यथा आवश्यकता वर्तते तथैव चन्द्रस्य आवश्यकता वर्तते। पादपानां, लतानां, नदीनां, वृष्टेः इति समेषाम् आवश्यकता वर्तते। तेन अस्माभिः स्वच्छः पवनः अवाप्यते। अतः इयं समग्रा एव प्रकृतिः वेदेषु एव वर्णिता वर्तते। सम्यक् उक्तं भवता यत् भारतीया संस्कृतिः पर्यावरण रक्षां स्वकर्तव्यं मत्वा तदर्थं प्रयासरतान् स्थातुं निर्दिशति स्म। अतः अत्र माता भूमेः पुत्रोऽहं पृथिव्याः इति आर्षवाक्यं पृथिवीं प्रति कर्तव्यबोधं स्मारयति। पृथ्वी मातेव रक्षणीया, सम्माननीया इति निर्देशयति। अत्र गायत्री मंत्र माध्यमेन न केवलं सूर्यं प्रति कार्तज्ञं निवेदितम् अस्ति, अपितु बुद्धेः सततोर्ध्वगतिशीलतायाः प्रार्थना कृता अस्ति। श्रीमन्, सम्प्रति धर्म विषये एका भ्रान्तिः समाजे प्रचलिता अस्ति यत् सम्प्रदाय विशेषः एव धर्म अस्ति। भारतीयायां संस्कृतौ उत संस्कृत भाषायां धर्म शब्दस्य कः अर्थः आसीदिति जिज्ञासा अस्ति। अत्यन्तं रमणीयः प्रश्नः। भवत्या आदौ या जिज्ञासा कृता यत् माता भूमिः पुत्रोऽहं पृथिव्या, नाम अत्र अस्य अयम् अभिप्रायः वर्तते यत् विश्वबोधः, राष्ट्रबोधः। राष्ट्रबोधस्य प्रभूत उदाहरणानि
नाम अगणितानि उदाहरणानि अस्माकं वेदेषु प्राप्यन्ते। एकम् उदाहरणम् इदानीम् अहं श्रावयामि। वयं राष्ट्रे जागृयाम पुरोहिताः। तत्र किं नाम राष्ट्रपदम्? राष्ट्रशब्देन कः अभिप्रायः? अपरं च एकम् अपरं वाक्यं वर्तते, कृण्वन्तो विश्वमार्यम्। अर्थात् अस्माकं वेदः राष्ट्रवादं पोषयति, विश्ववादं च पोषयति। वयं भारतीयाः अस्माकं स्वभारतराष्ट्रे सन्तः विश्वबोधम् आचरामः इति किमपि विशिष्टं महत्त्वम् अस्माकम्। अतः राष्ट्रबोधः पदे पदे वर्तते अस्माकं वेदेषु, अस्माकं शास्त्रेषु। प्रतिपदं राष्ट्रं विना अस्माकं जीवनं नास्ति। न केवलम् अस्माकं, न कस्यापि मानवस्य जीवनं सार्थकं न भवति राष्ट्रं विना। अतः राष्ट्रबोधस्य पदे पदे प्रयोगः वर्तते। अपरं च अथर्ववेदे पृथिवीसूक्तमस्ति। पृथिवीसूक्तस्य कः अभिप्रायः? नाम इयं समग्रा पृथिवी अस्माकं वन्दनीया। इयं पृथिवी एवं भूता वर्तते, तस्याः पृथिव्याः सम्मानः करणीयः, तस्याः पृथिव्याः उपासना करणीया। सा पृथिवी ईदृशी अस्ति। अतः एतादृश्यः अवधारणाः अस्माकं संस्कृतसाहित्ये वेदेष्वपि प्रथन्ते। धन्यवादः। अस्माभिः भारतीयां संस्कृतिं सम्यक् रूपेण अवगन्तुं संस्कृतसाहित्यस्य अध्ययनं करणीयमस्ति। यस्यां भाषायां यतोऽभ्युदये निःश्रेयसश्रद्धेः सा धर्मः इति उक्तम् अस्ति। यत्र च को धर्मः भूतदया इति निगदितम् अस्ति। मा हिंस्यात् सर्वाणि भूतानि इति निर्दिष्टम् अस्ति। परोपकारः पुण्याय इति आदिष्टम् अस्ति। तत्र वैमनस्य भावना पीडां जनयति। वर्धमानः जाति धर्म संप्रदाय लिंग भेदश्च चिन्ताजनकः जातोऽस्ति। महोदय, अधुना ज्ञातुम् इच्छामः यत् पुरा राजतन्त्र शासन व्यवस्था आसीत्, तत्र किं प्रजानां हितं सर्वोपरि आसीत्, राज्ञः हितं वा? इदानीम् अस्माकं पुरस्तात् महोदय प्रश्नद्वयम् आयात्। एकः प्रश्नः धर्मः। कः धर्मः? भवत्या सम्यक् आकलितं यत् वस्तुतः धर्मस्य किं स्वरूपं स्यात्। धर्मः किमु सम्प्रदायः, किमु धर्मः मनुष्यान् परस्परं पृथक् करोति इति न केवलम् अधुना, वस्तुतः समाजे सर्वस्मिन्नेव काले अयं कश्चन दृढः प्रश्नः। वस्तुतः धर्मस्य रूपं सम्प्रदायः नास्ति, रिलिजियन् इति वयं वदामः। धर्मः रिलिजियन् नास्ति। अस्माकं मनुः वदति धारणात् धर्म इत्याहुः। धर्मं धारयते प्रजाः, धर्मः धारयते प्रजाः। यद् अस्माभिः ध्रियते स एव धर्मः, स च धर्मः प्रजाः धारयति। अर्थात् यं वयं धारयामः, यश्च अस्मान् धारयति स एव धर्मः। तर्हि कः धर्मः? अस्माकं यथा वयं मनुष्याः, मनुष्यस्य मानविकत्वं, मनुष्यत्वमेव धर्मः। अस्माकं भवत्येव जानाति, शास्त्रेषु वयं पठामः, नाम प्रत्येकं वस्तुनः एका जातिः भवति। जातिः नाम यत् आङ्ग्लभाषया उच्यते कमन्। तत्र प्राणभूतं तत्त्वं तद् भवति। यथा भवति नारी, नारी इत्यस्याः जातिः भवति नारीत्वम्। अहं पुरुषः, मम जातिः भवति पुरुषत्वम्। वयं मानवाः, अस्माकं जातिः भवति मानवत्वम्। सा एव जातिः एव धर्मः। यदि अस्माकं मानवत्वं, शौर्यं, वीरत्वं, दया, दाक्षिण्यम्, उदारत्वम् इत्यादयः गुणाः न सन्ति, तर्हि धर्मः एव नास्ति इति अवश्यमेव विज्ञेयम्। अपरं च तत्र धर्मः, भवत्या अत्र जिज्ञासितं यत् धर्मस्य लक्षणम् एवं। वस्तुतः अस्माकं शास्त्राणि पुरुषार्थचतुष्टयं स्वीकुर्वन्ति। धर्मः, अर्थः, कामः, मोक्षश्च। तत्र को नाम धर्मः, को नाम अर्थः, को नाम कामः, को नाम मोक्षः इति तत्र पृथक् पृथक् स्वरूपम् एतेषाम् अस्ति। एतस्मिन् विषये अपि अस्माभिः सर्वैः एव विवेचनं करणीयम्। आश्चर्यम् आप्नोमि यत् भवद्भिः इदं ज्ञात्वा यत् राजतन्त्रव्यवस्थायामपि प्रजा एव केन्द्रे आसीत्। अतः रञ्जयति इति राजा इति शब्दार्थः प्रचलितः। प्रायः इदं वीक्ष्यैव महाकविः कालिदासः उक्तवान् अस्ति, प्रजानामेव भूत्यर्थं सा ताभ्यो बलिमग्रहीत् सहस्रगुणमुत्स्रष्टुम् आदत्ते हि रसं रविः। महाकविः भवभूतिस्तु उत्तररामचरितस्य आरम्भे उक्तवान् अस्ति, स्नेहं दयां च सौख्यं च यदि वा जानकीमपि आराधनाय लोकस्य मुञ्चतो नास्ति मे व्यथा। अस्माभिः सामाजिक, राजनीतिक, धार्मिक दृष्ट्या भारतीय संस्कृतेः उच्चता दृष्टा। अधुना तु समयसीमा चर्चामिमां संक्षेपयितुं निर्दिशति। तर्हि समासरूपेण वयं भवतः विचारं ज्ञातवन्तः। अनेन सहैव संस्कृतसौरभम् इति कार्यक्रमः समाप्यते। प्रणमामि नन्दमहोदय पुनरेकवारम्। अधुना अहम् आभासः अनुमतिं याचे। अस्तु,
अधुना विरमामः। जयतु संस्कृतं, जयतु भारतं, जयतु भारतीया संस्कृतिः। भवत्यै अपि नमो नमः।